गन्धा विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आगपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोरुचाय ब्राह्मये ब्राह्मं जनयन्तः अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यादर्श देवा असन्वसे श्रेष्ठते लक्ष्मीश्च पत्न्यौ होरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ यातम् इष्टं मनिषाणा मनिषाणा सर्वं मनिषाणा ॐ तच्छयोरावृणीमहे यज्ञाय दातुं यज्ञपतये दैवी स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे सञ्चतुष्पदे। ॐ शान्ति शान्ति।